सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिकौ सर्वस्य पृथ्व्या तिष्ठदशाङ्गुलम् पुरुष एवेदकौ सर्वं यद्भूतं जश्च भाव्यम् भूतामृतत्वशेषानो जतन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत् पुरुषः पादोऽस्येहा भवत् पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिष्टत पश्चात् भूमिमतो पुरः तस्माद्धज्ञात् सर्वभूतः संभृतं पृखदाज्यम् पशुंस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च ये तस्माद्धज्ञात् सर्वभूतरिचः मया कृष्णेन निहताः सार्जुनेन रणेषु ये प्रवर्तयिष्यन्त्यसुरा स्ते त्वधर्मं यदाक्षितो धर्मदेवा तदा भक्ता अहं नारायणो मुनि जनिषे कौशले देशे भूमो हि समगो द्विजः मुनिशापानृतां प्राप्ता नृषिंस्तात तथोद्धवम् ततो वीतसुरेभ्योऽहं सद्धर्मां स्थापयन्नज सद्धर्मां स्थापयन्नज। बोलो स्वामीनारायण भगवाननी जय, श्री हरि कृष्ण महाराजनी जय, श्री राधारमण देवनी जय, श्री लक्ष्मी नारायण देवनी जय, श्री नर नारायण देवनी जय, श्री गोपीनाथ जी महाराजनी जय, श्री मदन मोहन जी महाराजनी जय, श्री कष्टभंजन देवनी जय। अथ अष्टादशोऽध्यायः। सुव्रत उवाच स्वामिनारायणाय स्वाहा। पुष्पदोलोत्सवं द्रष्टुं जनास्तत्र सहस्रशः देशान्तरेभ्य आयाता आसन् भूपसयोषितः। स्वामिनारायणाय स्वाहा। शापाद्दुर्वाससो भूमौ ये जाता मुनयो नृषु भ्रमन्तस्तेऽपि तत्रायन्नसुरैर्बहुधार्दिताः। स्वामिनारायणाय स्वाहा। प्राप्ता जाति स्मृतिं कृष्ण एच्छया ज्ञात परस्परः जनेर्ज्ञात तत्त्वाश्च देवादेकत्र संज्ञताः। स्वामिनारायणाय स्वाहा। गिरेः प्रदक्षिणां कुर्वन् स्तान् परिक्रामतः पथि लक्षणैर्बुबुधे धर्मस्ते च तं मानुषाकृतिं। स्वामिनारायणाय स्वाहा। परस्परं मिलित्वा ते स्वस्ववृत्तान्तमादितः कथयामासुरखिलं कष्टचारुयथुजं। स्वामिनारायणाय स्वाहा। मुनिकृच्छ्रेक्षया धर्मो धर्मकृच्छ्रेक्षया द्विजः अव्यथन्ताथ मुनयो धर्मं प्राहुरिदं वचः। स्वामिनारायणाय स्वाहा। रौद्रं रौद्रस्य शापेन कृच्छमाप्तमिहासुरम् अस्माभिरत्तस्यान्तस्तदुक्तो द्रक्ष्यते कदा। स्वामिनारायणाय स्वाहा। धर्मस्थानः तद्वाक्यं नान्यथा भविता द्विजः अतो धैर्येण सोढव्यं कृच्छ्रं कृष्णे क्षणावधि। स्वामिनारायणाय स्वाहा। कार्यो अस्माभिरूपायोऽत्र कृष्णाराधनलक्षणः
येन तुष्टं स्वयं कृष्णः साक्षात् दत्यात् स्वदर्शनं स्वामिनारायणाय स्वाहा अहं कृष्णाष्टाक्षरस्य परुश्चर्यां विधानतः करिष्यामि तदङ्गानि यूयमप्यनुतिष्ठत स्वामिनारायणाय स्वाहा निशम्येत्थं धर्मवचो मूनयस्त्रे प्रहर्षिताः एव देवं हि कर्तव्यम् इति व्यवसिता नृप स्वामिनारायणाय स्वाहा तपस्यस्य द्वितीयायां कृष्णायामथ ते व्यदुः प्रारम्भं विष्णुयागस्य गुरुर्वारे च हस्तभे स्वामिनारायणाय स्वाहा यजमानस्तत्र पूर्वं समारेभे स्वयं वृषः कृष्णमन्त्रपुरश्चर्या यथाशक्ति यथाविधि स्वामिनारायणाय स्वाहा श्रीमद्भागवतं केचित् पुराणं पेठुरादरात् पुरश्चर्या विधानेन वासरे सप्तभिः स्वामिनारायणाय स्वाहा भारते भगवद्गीता यास्ति नाम केचन पाठन श्रीवासुदेवमाहात्म्यं पठन्ति च स्म केचन स्वामिनारायणाय स्वाहा विष्णुर्नाम सहस्राख्यं स्तोत्रं पेठुश्च केचन कतिचिद् विष्णुगायत्रीं जपन्ति स्म यथाविधि स्वामिनारायणाय स्वाहा श्रीनारायण वर्मे के पेठुर्विप्रा उदङ्मुखाः नाम स्मरणं मात्रं च केचित् कृष्णस्य चक्रिरे स्वामिनारायणाय स्वाहा श्रीमद्भागवतस्थां च रासलीलोपवर्णनां पञ्चाध्यायीं दृढमतिर्नित्यं भक्तिः पपाठ च स्वामिनारायणाय स्वाहा निशि सुप्तेऽखिले जने गीतगोविन्दगायनं वीणामृदङ्गादियुतं सर्वे संहत्य चक्रिरे स्वामिनारायणाय स्वाहा एवं समाराधयतां कृष्णं तेषां यतात्मनां वैशाखस्य सिता प्राप्ता मोहिन्येकादशी नृप स्वामिनारायणाय स्वाहा तपः कृशतराङ्गेषु तेष्वापन्नेष्वथः प्रभुः प्रीतः करुणया कृष्णो दद्दो साक्षात् स्वदर्शनं स्वामिनारायणाय स्वाहा अखण्डरासलीलायां गोलोके यादृशः स्वयं तादृशो दृश्यत तदा स वृन्दावनचन्द्रमाः स्वामिनारायणाय स्वाहा श्रीकृष्णस्य महापूजां कृत्वा तिन्निशि जाग्रतः ब्राह्मे मुहूर्ते ददृशुः सहसा ते सितं महः स्वामिनारायणाय स्वाहा कोटिकोटीन्दुसूर्याभे सच्चिदानन्दलक्षणे तस्मिंस्ते ददृशुः कृष्णं सर्वे महसि भूयसि स्वामिनारायणाय स्वाहा नूतनाम्बुधर सुन्दरमूर्तिं तेजसातिमहसासितभासं कोटिमन्मथ विमोहनरूपं वह्निद्योतकनकप्रभवस्त्रं स्वामिनारायणाय स्वाहा पाणिपद्मयुगलेन च वेणुं सन्निधाय रुचिराधरबिम्बे वादयन्तमुरुधास्वरभेदैः नटवरोचितवेषं स्वामिनारायणाय स्वाहा नेकरत्नतिथिचित्रकिरीटं मीनराजसमकुण्डलशोभं स्थूलवृत्तसममौक्तिकमालं चारुगन्धकुसुमोत्तमहारं स्वामिनारायणाय स्वाहा भालकैसरविशेषककान्तं लम्बमानसुमशेखरराजिं हेमरत्नमयभूरिविभूषं पूर्णशारदसुधांशु समास्यं स्वामिनारायणाय स्वाहा शारदाभिनवजन्मविनिद्रां भोरुहच्छदसमायतनेत्रं सूक्ष्मवक्रमृदुमेचककेशं दर्शनीयनिखिलावययाभं स्वामिनारायणाय स्वाहा भैष्मी राधा लक्ष्मणा सत्यभामा सत्या भद्रा जाम्बवत्यादिभिश्च स्त्रीभिः प्रेम्णा पूज्यमानाङ्घ्रिपद्मं दृष्ट्या तासामाददानं मनांसि स्वामिनारायणाय स्वाहा नन्देन रामेण यशोदया च पत्या समं देवककन्ययापि नन्दासुभद्रासुरभिमुखाभिर्गोभिश्च सस्नेहमीक्षमाणं स्वामिनारायणाय स्वाहा शृङ्गारिकद्रव्यकरैरनेकैर्गोपाङ्गनानाम् अभिताश्च यूथैः प्रीत्यैक्षमाणाननपद्मराजन्
मीतस्मितानन्दितभक्तलोकं स्वामिनारायणाय स्वाहा तं दृष्ट्वा परमानन्दं प्राप्तास्ते तु सविस्मयं प्रणम्यं दण्डवद् भूमौ बद्धाञ्जलिपुटाः स्थिताः स्वामिनारायणाय स्वाहा मूर्तो भगवतस्तेषाम् इन्द्रियाणां तु वृत्तयः कृष्टास्तस्थुस्ततो जातास्ते काष्ठप्रतिमा इव स्वामिनारायणाय स्वाहा कृष्णेच्छयेत्थं तु मुहूर्तमेव ते तस्थुस्तयेवाथ पुनर्वपुः स्मृतिं प्रापुस्ततस्य पुरः स्थितो वृषस्तुष्टावसाकं मुनिभिस्तमीश्वरं स्वामिनारायणाय स्वाहा इति श्रीसत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे प्रथमप्रकरणे विष्णुयागारितश्रीकृष्णदर्शनानन्दनिरूपणनाम अष्टादशोऽध्यायः स्वामिनारायणाय स्वाहा अथ एकोनविंशोऽध्यायः धर्म उवाच स्वामिनारायणाय स्वाहा भगवंस्तव दर्शनं नृणाम् अखिलाघोगविनाशनक्षमं प्रतिलब्धमिहाद्य चापदाम् अखिलानामपि वारणं लघु स्वामिनारायणाय स्वाहा त्वमसि प्रभुविष्णुरीशिता जगतामादिरनादिबन्धरित् क्षरतोऽक्षरतस्तथा परो ननु कर्ता पुरुषोत्तमः प्रभो स्वामिनारायणाय स्वाहा तव धाममतं परात् परं बृहदेष्वाक्षरमन्वयं सदा अतितेजसि तत्र राजसे सकलेश्वर्यपुरोगशक्तिभिः स्वामिनारायणाय स्वाहा समकारणवासुदेवमुख्य प्रथितव्यूहवपुर्धरस्त्वमेव सकलैरपि सात्वतैरभिज्ञैर्विधिना तन्त्रमयेन पूज्यसे वै स्वामिनारायणाय स्वाहा जगतो जननं च पालनं हरणं चापि करोषि ईश्वरः विधिविष्णुहराकृतिर्दधाग् निगमादि प्रतिपादि तत्स्रवः स्वामिनारायणाय स्वाहा तनुतां भुवि धर्मवर्त्मनि पृथुला धर्मपथैरुपागते अवितुं तदिह प्रजायसे बहुधा साधुसुरांश्च भूतले स्वामिनारायणाय स्वाहा तिमिरूपधृता समाह्यता निगमः प्राग्भवितादिदेत्यतः कामठाकृतिना तथा ददे निजपृष्ठे ननु मन्दराचलः स्वामिनारायणाय स्वाहा क्षितिरुन्निदधे ग्रदंष्ट्रया भवतासूकररूपिणां बुधेः नरसिंहवपुर्धृता तथा निहतो दैत्यपतिर्जितान्तकः स्वामिनारायणाय स्वाहा चलितश्च बलिस्त्वया हरे वपुषा वामनकेन कौतुकात् धरणिं व्यदितान् नृपान्वयां जमदग्नेस्तनयो भवान् भवन् स्वामिनारायणाय स्वाहा हतवानसि राघवः पुरा बलिनं कौणपयूथपाधिपं जनरावणमीश रावणं विहिताम्भोनिधिसेतुबन्धनः स्वामिनारायणाय स्वाहा मधुपुरी प्राग्वसुदेव देवकी सुतत्वमेत्यव्रजमागतोऽस्यथ गोपी व्रजभूरि दुर्व्यथां हरन् वयहर्षिर्यमुना तटेऽत्र च स्वामिनारायणाय स्वाहा निहत्य कंस प्रहिताननेकान् दैत्यांश्च गोपीजनवल्लभस्त्वं गत्वा पुनर्जन्म भुवं जघन्थ साधुद्रुहं मातुलमोग्रसेनीं स्वामिनारायणाय स्वाहा द्वारावती मेत्यरमा स्त्रीस् उदूह्य चाविष्कृतभूरिरूपः भूभारभूतानसुरान् वृषद्रुहो हत्वाद्य धर्मं प्रथयांश्चकर्थ स्वामिनारायणाय स्वाहा नरेण साकं च गजाह्वयादौ
क्रीडन् निजप्रेष्ठतमेन भूमन् पाण्डोः सुतानामपि सप्रियाणां चकर्थनाथ प्रियमीश्वरस्त्वं स्वामिनारायणाय स्वाहा। कृतवानसि दैत्यमोहनं ननु बुद्धोऽथ विधास्यते त्वया हननं च दुरात्मना कले रवसाने भुवि कल्किना प्रभो स्वामिनारायणाय स्वाहा। त्वया रियन्ते निजसेवकानाम् आपद्गणानाथ मुहुर्धरायां ब्रह्मण्यदेवोऽसि सदा स्वतन्त्रः कारुण्यमस्मासु विधेह्यतोऽद्य स्वामिनारायणाय स्वाहा। सूरत उवाच स्वामिनारायणाय स्वाहा इति संस्तूय मुनिभिः सह श्रीपुरुषोत्तमं देवशर्मा भवत्तुष्णीमानन्दाश्रुत्वलेक्षणं स्वामिनारायणाय स्वाहा। अथ कृष्णं तमालोक्य प्रत्यक्षं दिव्यविग्रहं बद्धाञ्जलिपुटा भक्तिः प्रणनाम मुदा प्रभुं स्वामिनारायणाय स्वाहा। स्मरन्ति भक्तवश्यत्वं तस्य वृन्दावने प्रभोः गिरागद्दयास्तोषी द्रष्टमाश्रुपूर्णदृक् स्वामिनारायणाय स्वाहा। भक्तिरुवाच स्वामिनारायणाय स्वाहा। आनन्दमानन्दकरं दयालुं वन्दारुमन्दारपदारविन्दं तं नन्दगोपस्य च नन्दनं त्वां वन्दे सदानन्दितभक्तवृन्दं स्वामिनारायणाय स्वाहा। मुकुन्दमानन्दनिधिं वदन्तं नन्दालये काकलिकाममन्दं हेयङ्गवीनं गमयाम्बमेति वन्दे यशोदाङ्गतं बृहत्त्वां स्वामिनारायणाय स्वाहा। उलूखलेयो नवनीतचौर्ये यशोदया कोपितया बबन्धे दरत्रपानं प्रमुखोऽश्रुनेत्रस्तं त्वां भजे भीतदृगीक्षिताम्बं स्वामिनारायणाय स्वाहा। यः स्तोभितो गायत गोपिगार्भिर्नर्तभूयो बिभरां बभूव उन्मानकं पीठकपादुकेतं वन्दे क्षिपन्तं च भुजोत्तदग्रे स्वामिनारायणाय स्वाहा। गोपालबालैः कृतखेलनाय गोवत्ससञ्चारणतत्पराय वंशीरवानन्दितगोकुलाय नमोऽस्तु ते नर्तितमर्कटाय स्वामिनारायणाय स्वाहा। वृन्दावने गोधनचारणाय गोवर्धने नावितगोकुलाय कृष्णाय गोपीजनवल्लभाय नमोऽस्तु राधारमणाय तुभ्यं स्वामिनारायणाय स्वाहा। स्वेक्षोधृतानेकचराचराय जिघांसुदैतेयविमुक्तिदाय अघोघसद्यः क्षयकारिनाम्ने तुभ्यं नमः स्कन्धविलम्बिदाम्ने स्वामिनारायणाय स्वाहा। वृन्दावने पूर्णशशाङ्करम्ये निशाशु सर्वास्वपि शारदीषु योरीर्मदगोपवधूरनेकास्तावद्वपुस्तं प्रणम्यामहं त्वां स्वामिनारायणाय स्वाहा। ब्रह्मेशेन्द्रशशाङ्कगीष्पतिमुखा ब्रह्मर्षिजेत्रित्वता कामं वाममखर्वगर्वनिभृतं रासोत्सवे सङ्गतं क्रीडां वल्लभवल्लभाभिरभितः
शृङ्गारशास्त्रोदितां कुर्वन्नेव जिगेथनाथ शरणं प्राप्तास्मि तं त्वामहं स्वामिनारायणाय स्वाहा सूरत उवाच स्वामिनारायणाय स्वाहा इति स्तुत्वा च तं नत्वां व्यरमत्प्रेमवत्यपि तानाह भगवान् भक्तास्तुष्टात्मदृणुतेप्सितं स्वामिनारायणाय स्वाहा धर्मस्तमूचे भगवन् सुरेर्मनुजच्छलैः उपद्रुता भृशं सर्वे वयं त्वां शरणं गताः स्वामिनारायणाय स्वाहा तेभ्यस्तत्कृतदारिद्र्या भीतान् तस्मान्स्त्वमेव हि पातु कः समर्थोऽसि ततः पालय केशव स्वामिनारायणाय स्वाहा इति ब्रुवन्तं श्रीकृष्णो बन्धाञ्जलिं पुटं वृषम् उवाच धर्ममाभष्टयूयं दुष्टासुरो घतः स्वामिनारायणाय स्वाहा असुरः सर्वे एवेते सन्ति युष्मत्प्रीडिकाः मयि पूर्वद्बद्धवेरा मत्परा भवकामुकः स्वामिनारायणाय स्वाहा युष्मान्मदीयान् विज्ञाय पीडयन्ति विशेषतः उपद्रवन्ति देवांश्च सुरामांस निवेदनैः स्वामिनारायणाय स्वाहा भारभूता भुवो ये ते मन्दन्येन तु केनचित् न विनाशयितुं शक्या दम्भिच्छादिदुष्क्रियः स्वामिनारायणाय स्वाहा अतोऽहमेव पुत्रत्वं दम्पत्योर्युवयोर्वृष प्राप्य तन्निग्रहं सम्यक् करिष्यामि न संशयः स्वामिनारायणाय स्वाहा साकं भवद्भिर्मुनिना शप्तोऽस्मि बदरीवने दुर्वाससाहमपि तद्भविष्यामि नराकृतिः स्वामिनारायणाय स्वाहा सपत्नीकस्य तेभ्यो मुनीनां चामृदान्धसां कर्तास्मि रक्षणं भद्रहरिनाम्नात्र विश्रुतः स्वामिनारायणाय स्वाहा एते हि साकं यथा भक्तेर्विहरात्मत्र सर्वदा तथैव सह युष्माभिः रस्ये सोऽहं चरन् भुवि स्वामिनारायणाय स्वाहा नाशमेष्यति दारिद्र्यम् अद्यारभ्य तवानघ धनधान्यादिसम्पच्च भाव्याते पूर्वतोऽधिका स्वामिनारायणाय स्वाहा शापा दुर्वाससो युष्मान् मोचयिष्यामि च द्रुतं धर्ममेकान्तिकं क्षीणं प्रथयिष्यामि सर्वथा स्वामिनारायणाय स्वाहा मन्मन्त्रस्य जपं येत्र करिष्यन्ति भवानिव पाठं च श्रीभागवत पुराणादिर्विधानतः स्वामिनारायणाय स्वाहा तेषां मनोरथः सर्वः सिद्धिप्राप्स्यति निश्चितः देहान्ते धाम परमं मम प्राप्स्यन्ति ते ध्रुवं स्वामिनारायणाय स्वाहा श्वेतद्वीपे च वैकुण्ठे गोलोके धाम्नि ये मम ऐश्वर्यभोगास्तान् सर्वान् प्राप्स्यन्त्येव हि ते ध्रुवान् स्वामिनारायणाय स्वाहा इति वृषमभिधाय सर्षिवृन्दं कृतकरुणोऽत्र तिरोदधे स कृष्णः प्रमुदित ऋषिभिः सहाथ धर्मो व्रतविधिमाशु समापयं बभूव स्वामिनारायणाय स्वाहा इति श्रीसत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे प्रथमप्रकरणे धर्मादिकृत श्रीकृष्णस्तुतिवरप्रदाननिरूपण नाम 19विंशोऽध्यायः स्वामिनारायणाय स्वाहा अथ विंशोऽध्यायः सूरत उवाच स्वामिनारायणाय स्वाहा जपात्मकं विष्णुयागं यथाशक्ति समाप्यते विदधुः पारणाभूपं कृष्णे क्षणमहामुदः स्वामिनारायणाय स्वाहा ततस्थे संविदं चक्रुः स्थित्वैकत्र परस्परं कस्याप्यग्रे कदाप्येतद् वृत्तं वाच्यं ननस्त्विति स्वामिनारायणाय स्वाहा प्रादुर्भूते तु कृष्णेऽत्र गोप्तुं शक्येत केन तत् तदा तु कापि नैवास्ति चिन्ता यत्सोत्वदीश्वरः स्वामिनारायणाय स्वाहा विधायेत्थं संविदं ते मिलित्वा च परस्परं नमस्कृत्य च सर्वेऽपि स्वं स्वं स्थानं ततो ययुः स्वामिनारायणाय स्वाहा महर्षिणां च धर्मस्य पूर्वजन्मस्मृतिस्त्विह आसीत् क्वचित् क्वचित् चिद्राज अन्न तु नित्यं हरिच्छया स्वामिनारायणाय स्वाहा
धर्मः सभार्यः सम्प्रीतः सम्पूर्णस्वमनोरथः गच्छन् स्वग्राममापेदे पुनस्तन्नैमिषं वनं स्वामिनारायणाय स्वाहा। तत्राण्ये चरन्तो तो वृक्षजालसमाकुले आगच्छतो सुरान् कांश्चित् दृष्ट्वा तां जहतुः स्मृतिं स्वामिनारायणाय स्वाहा। महामार्गस्मृतिर्नष्टा प्रान्तरे भ्रमतोस्तयोः इयाय भानुमानस्तं ग्रामः प्राप्तो न कश्चन स्वामिनारायणाय स्वाहा। निषेधस्तुस्तो तत्रैव क्व यावोऽध्यान्तयित्युभो युक्तो धैर्येण महता क्षुधितो तृषितो नृप स्वामिनारायणाय स्वाहा। तौ तत्र देवादुपयातमेकम् अपश्यतां कञ्चन मेघनीलं तपस्विनं रक्तविवृत्तनेत्रं जटाधरं रौद्रवपुः करालं स्वामिनारायणाय स्वाहा। खल्वाटशीर्षं धृतवर्णिवेशं तं सीद एवायमिति प्रणम्यं बद्धाञ्जलिस्तत्पुरतः सतस्थो धर्मस्तमुचे वचनं तपस्वी स्वामिनारायणाय स्वाहा। कस्त्वं सभार्यो भ्रमसि प्रदोषे दुर्गेऽपि कान्तार इहासि धीर यथा वदेतत् कथयाशु सर्वम् इति ऋतस्तेन जगादधर्मः स्वामिनारायणाय स्वाहा। विप्रोस्मयं कोसलदेशजन्म देवाभिदो वेरिभयाति खिन्नः वृषं दरिद्रश्च विहात गेहो वृन्दावनं क्षेत्रमगां हि वर्णिन् स्वामिनारायणाय स्वाहा। आराध्य कृष्णं जप विष्णुयाग विधानतः प्राप्य वरं च तस्मात् व्रजन् गृहं दैववशाच्युताध्वा भ्रमन् भवन्तं मुदितोऽस्मि दृष्ट्वा स्वामिनारायणाय स्वाहा। कृष्णाभिधान श्रवणोत्थमन्युर्भूयः सवर्णितमुवाच धर्मं कृष्णाद्वरः को भवताप्त एतद् वहीत्यथोवाच तपस्विनं सह स्वामिनारायणाय स्वाहा। कृष्णं प्रसन्नं प्रतिसर्वमुक्तं मयात्मदुःखं विहितं सपत्नैः तदा स मामाहतवारयस्तु सन्ति क्षमायामसुराः सर्वे स्वामिनारायणाय स्वाहा। तिष्यावतारस्य सुयोधनस्य साहाय्यकर्तार इमे पुरासन् भीमार्जुनाद्यैर्युदितेषु क्वचिद् दत्ता मया केऽपि बलेन चान्ये स्वामिनारायणाय स्वाहा। तत्रापि ये वैरधिया मदीयं सम्बन्धमापुर्भुवि वीक्षणादिं प्रपेदिरेते तु निजेष्टमुक्तिं दैत्यास्तथा दानवराक्षसाश्च स्वामिनारायणाय स्वाहा। मृताश्च ये विषयिके सुखेत्र निबिद्धतर्षा दृढवासनाश्च मद्वेर्भाज खलु तेद्य जातः सन्ति क्षमायामसुरः पुनश्च स्वामिनारायणाय स्वाहा। त्वां धर्मनिष्ठं ननु धर्ममेव विदन्त एते च मदीयरूपं मद्वैरनिर्यातन भूरि कामा रुजन्ति चान्यानपि मामकीनान् स्वामिनारायणाय स्वाहा। तवेव पुत्र त्वमुपेत्य तस्मात् तान्नाशयिष्यामि किलामरारिन् वरं प्रदायेत्थमभूतिरोसा
વહમ વ્રજન સ્વાલયમાગતોત્ર સ્વામિનારાયણાય સ્વાહા. સુવ્રત ઉવાચ સ્વામિનારાયણાય સ્વાહા. કૃષ્ણોત્કર્ષમયીમિત્થં સ્વાપકર્ષોપલક્ષણાં શ્રુત્વા ધર્મગિરં સોભૂત અતિકોપાકુલો નૃપ સ્વામિનારાયણાય સ્વાહા. દહન્નીવ દૃશા ધર્મ અધરમ ચરદેર્દર્શન ઉવાચ વિપ્રપુત્રસ્તે સ કૃષ્ણો ભવિતા ધ્રુવમ સ્વામિનારાયણાય સ્વાહા. તસ્ય સર્વાન ગુણાન દોષાન અદ્યાહં વેદ્મિના પરઃ અસ્મત્પ્રિયસ્યા પ્રિયકૃત સદુર્યોધન ભૂભુજઃ સ્વામિનારાયણાય સ્વાહા. મહ્યમ તેન મહદ્દુઃખમ પાર્થ સારથિનામ દદે દુર્યોધનમ સખમ માતુમ વિદ્ય અશ્વત્થામ સંજ્ઞિતમ સ્વામિનારાયણાય સ્વાહા. મત્પ્રિયાસુરસંઘસ્ય પ્રીતયેતો મયા દ્વિજ શાપ ઉત્સૃજ્યતે પૂર્વ વૈરનિર્યાતનાય વૈ સ્વામિનારાયણાય સ્વાહા. સ તે પુત્રો ન શક્નોતુમ શસ્ત્રમ ધારયિતુમ ક્વચિત વિનાયેન ભવન્નેવ નિજ વૈરી વિનાશનમ સ્વામિનારાયણાય સ્વાહા. શૂરો મહાનપી પુમાન નીતિશાસ્ત્રાર્થવેદ્યપી વિનાશસ્ત્રમ શસ્ત્રુવધે ક્ષમતે ન કદાચન સ્વામિનારાયણાય સ્વાહા. ઉલ્લંઘ્ય સતુ મદ્વાક્યમ ધારયિષ્યતિ કરહિચિત શસ્ત્રમ ચેત પ્રાપ્સ્યતિ તદા સ્વવૈરિભ્યઃ પરાભવમ સ્વામિનારાયણાય સ્વાહા. શપ્ત્વેત્થમ ભવદ્રોણી રદૃશ્યોથ દ્વિજો વને તચ્છાપચિંતયા ખેદમ પ્રાપ્નુતઃ સ્મ વૃષમ નૃપ સ્વામિનારાયણાય સ્વાહા. અપાર વિપદંબોધો મગ્નયોરસહાયયો કૃષ્ણેચ્છાલબ્ધમેકં હિ ધૈર્યતરણિતાં યયો સ્વામિનારાયણાય સ્વાહા. સ્ત્રી સ્વભાવાત ખિદ્યમાનાં ધર્મઃ પ્રેમવતીં તદા ઉવાચ ભદ્રે સિદ્ધં નઃ કાર્યં દૈવેન વિઘ્નિतं સ્વામિનારાયણાય સ્વાહા. સર્વવિઘ્ન નિવૃત્ત્યર્થમ વ્રતમ ગણપતે સતિ પ્રોક્તમસ્તિ પુરાણેષુ સ્વમનોરથ સિદ્ધદમ સ્વામિનારાયણાય સ્વાહા. વૈવાહિકોત્સવાન્તે ચાપ્યાવયોઃ સ્વપુરં વ્રજન એતદ્વ્રतं કાર્યમિતિ મત્પિતાપ્યાદિદેશ માં સ્વામિનારાયણાય સ્વાહા. કૃષ્ણસ્યાવતારો હિ પ્રોક્તોસ્તિ ગણનાયકઃ અતસ્તસ્યં વ્રતમ નૃણાં સર્વસંકષ્ટનાશનમ સ્વામિનારાયણાય સ્વાહા. ભાદ્રશુક્લચતુર્થ્યાં તत् કરિષ્યાવોનુવત્સરં તેન તુષ્ટઃ સ વિઘ્નેભ્યો રક્ષણં નૌ કરિષ્યતિ સ્વામિનારાયણાય સ્વાહા. એવં તો નિયમં વિપ્રો મનસા ચક્રુતુર્નૃપ ભક્તિમુચે પુનર્ધર્મો દુઃખશોકહરં વચઃ સ્વામિનારાયણાય સ્વાહા. દુઃખમેતાદૃશં ભૂમા વાવાભ્યામેવ સુંદરી પ્રાપ્તમિત્યેવ મામં સ્થાયતો દુઃખમયં જગત સ્વામિનારાયણાય સ્વાહા. પૂરા શ્રીરામચંદ્રેણ સહ પત્ન્યા ચ બંધુના ભુક્તિમેષનાપી દુઃખમ વનવાસવતા ભૃશં સ્વામિનારાયણાય સ્વાહા. ઇત્યુક્ત્વા કથયત્તસ્ય શ્રીરામચરિतं વૃષઃ હનુમન્મહિમોપેतं નિશોયામાસ્ત્રયો ગતાઃ સ્વામિનારાયણાય સ્વાહા. શૃણ્વન્તિ સા તત્ર તત્ર સાહાય્યં જાનકીપતે મુહુઃ હનુમતા ચિંતયામાસ ચેતસી સ્વામિનારાયણાય સ્વાહા. અહો નઃ કુલદેવોऽસ્તિ હનુમાન રામવલ્લભઃ ઉપેક્ષતે સોऽપि કથં સમર્થોऽસ્માન મહાપદી સ્વામિનારાયણાય સ્વાહા. હનુમન રક્ષેતિ યાવત દદ્દતિ સાગિરમ તાવત પ્રત્યક્ષતા પ્રાપમ મારુતિર્વિપ્રરૂપ ધૃત સ્વામિનારાયણાય સ્વાહા. સહિ રામકથાં રાત્રૌ કીર્ત્યમાનાં સ્ત્રિયં પ્રતિ ધર્મેણ શ્રોતુમાયાતસ તત્રાદૃશ્યો જનૈઃ સ્થિતઃ સ્વામિનારાયણાય સ્વાહા. પ્રત્યક્ષીભૂયતો પ્રાહ ભક્તે ધર્મવ્યથાન્ત્યજ કુલદેવોऽસ્મિ હનુમાન યુષ્માકં રક્ષિતાસ્મિ વઃ સ્વામિનારાયણાય સ્વાહા. દ્રૌણેઃ શાપેન વાં પુત્રો ધારયિષ્યતિ નાયુધં તથાપિ જેતું ત્રૈલોક્યં શક્તો ભાવ્યઃ સ વૈ ધિયા સ્વામિનારાયણાય સ્વાહા. ભવિતા સત્વશક્ત્રોऽપી સદા વૈરીભજોન્જિતઃ દારિદ્ર્ય દુઃખમપી તે નાશયિષ્યતિ નિશ્ચિતં સ્વામિનારાયણાય સ્વાહા.
इत्युक्त्वा तौ महामार्गं प्रापय्याश्चर्यमानसौ तिरो बभूव हनुमांस्तौ ततो गन्तुमेच्छत नारायणाय स्वाहा। तत् आरभ्य तावास्तं गत सर्वव्यथो नृप प्राप्यमाणन्न वस्त्राद्यो निश्चित्यो स्वस्थमानसो स्वामिनारायणाय स्वाहा। महामार्गेण चलितौ पूर्वदृष्टेन निर्भयौ चिन्तयन्तौ च हृदये श्रीकृष्णं भक्तवत्सलं स्वामिनारायणाय स्वाहा। प्रीणयन्ति पतिं वाक्यैः प्रेम्णा प्रेमवती पथि वृतं हनुमतो प्राक्षित् चिरञ्जीवित्वलक्षणं स्वामिनारायणाय स्वाहा। निशम्य च निशाम्यापि प्रभावं श्रीहनुमतः आनन्दः परमो नाथ जायते मम चेतसि स्वामिनारायणाय स्वाहा। चिरञ्जीवी कथं जातः स्वामिन् पवननन्दनः दिवं विहाय भूलोके स्थितो नित्यं करोति किं स्वामिनारायणाय स्वाहा। इति प्रीत्या प्रेमवत्या पृष्टो धर्म उवाच तां हनुमांश्चिरजीव्यस्ति सीतारामप्रसादतः स्वामिनारायणाय स्वाहा। निहत्य रावणं युद्धे स्वसैन्यपरिवारितः इत्यायोध्यां नृपं पदमद्य तिष्ठत स राघव स्वामिनारायणाय स्वाहा। वानरा राक्षसा रुक्षा दिव्यरूपधरः सति तद्वियोगासहास्तत्र न्यवसन्नेकहायनं स्वामिनारायणाय स्वाहा। तं छत्रचामराद्यस्ते सेवमाना दिने दिने प्रेमवृद्धिं परा प्रापुर्विस्मृताखिललौकिकाः स्वामिनारायणाय स्वाहा। स्वस्वगृहान् प्रेषयिष्यन्नयातः स्वाग्रतोऽपि तान् तत्सन्मानं प्रभुश्चक्रे वस्त्रभूषाधनादिभिः स्वामिनारायणाय स्वाहा। यथोचितं मानयित्वा सुग्रीवादीन् स वानरान् किष्किन्धां प्रेषयामास शास्त्रुनेत्रान् बलाद्विभुः स्वामिनारायणाय स्वाहा। तदा गमिष्यन् हनुमान् स्रवत्प्रेमाश्रुलोचनः परित्यक्तुमशक्तस्तं बद्धाञ्जलिपुटो ब्रवीत् स्वामिनारायणाय स्वाहा। स्नेहो मे परमः स्वामिन् त्वयि तिष्ठतु नित्यदा भक्तिश्च नियतां वीर भावो नान्यत्र गच्छतु स्वामिनारायणाय स्वाहा। यावत्तव कथा राम प्रचरिष्यति भूतले तावत्ताः सर्वदा शृण्वन् जीवाम्यत्रेति मे रुचिः स्वामिनारायणाय स्वाहा। स्थितं किं पुरुषे खण्डे गन्धर्वा अपि मां सदा श्रावयेयुः कथा राम तवेति मम याचितं स्वामिनारायणाय स्वाहा। त्वत्कथामृतपानेच्छा यथा मे हृदि वर्तते तथा न दिव्यलोकेच्छा नैश्वर्येच्छा न निष्ठितं स्वामिनारायणाय स्वाहा। एवं ब्रुवाणं रामस्तु हनुमन्तं वरासनात् उत्थाय सस्वजे स्नेहाद् वाक्यमेति दुवाच च स्वामिनारायणाय स्वाहा। एवमेतत् कपिश्रेष्ठ भविष्यति न संशयः वरदानेन मे सर्वं स्यात्स्यत्येव त्वदीप्सितं स्वामिनारायणाय स्वाहा। इति लब्धवरो रामाद् हनुमानिः सुव्रते रघुनाथ कथा प्राणश्चिरञ्जीविः वर्तते स्वामिनारायणाय स्वाहा। यत्र यत्र कथा भूमौ रामचन्द्रस्य जायते तत्र तत्राप्यसौ गत्वा शृणोति वरदानतः स्वामिनारायणाय स्वाहा। त्वत्समीपे मया रात्रौ कथ्यमानां कथामसौ श्रोतुं नूनमुपायातो यातो दत्त्वा वसदर्शनं स्वामिनारायणाय स्वाहा। गणेशव्रतसङ्कल्पाद् विघ्ननाशे हनुमता दत्तं स्वदर्शनं तेन कार्यसिद्धिरभूद्धिनः स्वामिनारायणाय स्वाहा। इति भर्तुर्वचः श्रुत्वा प्रीता भक्तिर्भूनृप तया सह यथाशक्ति व्रजन् स्वग्रामपासः स्वामिनारायणाय स्वाहा। सार्धमासेन सम्प्राप्तं स्वग्रामं तं समेत्य च स्वजनाज्ञातयः सर्वे भृशं मुमुदुरे नृप स्वामिनारायणाय स्वाहा। श्रीकृष्णस्य प्रतापेन वैरिणः सकला अपि मित्रिणा वा भवंस्तस्य बिभ्यति स्म तदक्षिणात् स्वामिनारायणाय स्वाहा। धान्ययान पशुद्रव्य समृद्धिस्तस्य वेश्मनि ततः पूर्वाधिकैवासीद् वर्धमानानुवासरं स्वामिनारायणाय स्वाहा। इत्थं हरेः प्रासादस्य जातत्वासद्विजोत्तम हरिप्रसाद नाम्नेव विश्रुतोद्भुत पुनः क्षितो स्वामिनारायणाय स्वाहा।
भगवानथ जीवानां श्रेयसे करुणानिधिः नरनारायणोद्देशान्नृत्वं स्वीकर्तुं मह्यत स्वामिनारायणाय स्वाहा। एकमूर्तिं स्वेन कृत्वा द्विरूपं तन्निजेच्छया धर्मसरदयाम्भोज आविरासिद्धसोगुनृप स्वामिनारायणाय स्वाहा। आविर्भावं भगवतः स्वस्मिन् जातं विवेदसः कान्त्यातिमर्त्यया राजन्नाकस्मिक्या च सम्पदा स्वामिनारायणाय स्वाहा। गर्भ ततो सावृतु षोडशेहिनी गुरो च पुष्ये निदधार भक्तो सा तेन भूमो शुशुभे शुभांगी श्रीदेवहूतीव विरोचमाना स्वामिनारायणाय स्वाहा। इति श्री सत्संगीजीवने नारायणचरित्रे धर्मशास्त्रे प्रथमप्रकरणे धर्मस्याश्वत्थामशापस्वग्रामप्रत्यागमनिरूपण नाम 20ोऽध्यायः। स्वामिनारायणाय स्वाहा। बोलो स्वामिनारायण भगवाननी जय। जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी सहजानंद दयाळु सहजानंद दयाळु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी। चरण सरोज तमारा वंदु कर जोड़ी प्रभु वंदु कर जोड़ी चरणे शीश धराति चरणे शीश धराति दुख नाख्या तोड़ी प्रभु जय सद्गुरु स्वामी। नारायण नर भ्राता द्विज कुल तनुधारी प्रभु द्विज कुल तनुधारी पामर पतित उधार्य पामर पतित उधार्य अगणित नर नारी प्रभु जय सद्गुरु स्वामी। नित्य नित्य नौतम लीला करता अविनाशी प्रभु करता अविनाशी 68 तीरथ चरणे 68 तीरथ चरणे कोटि गया काशी प्रभु जय सद्गुरु स्वामी। पुरुषोत्तम प्रगटनु जे दर्शन करशे प्रभु जे दर्शन करशे काल कर्म थी छोटी काल कर्म थी छोटी कुटुंब सहित तरशे प्रभु जय सद्गुरु स्वामी। अवसर करुणा निधि करुणा बहु कीधी वाले करुणा बहु कीधी मुक्तानंद कहे मुक्ति मुक्तानंद कहे मुक्ति सुगम करी सीधी प्रभु जय सद्गुरु स्वामी। जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी। सहजानंद दयालु सहजानंद दयालु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी। बोलो स्वामीनारायण भगवाननी जय। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।